नमो नमः महोदय। नमो नमः। मम स्वास्थ्ये सम्यक् नास्ति तर्हि अपि यदा आवश्यकता भविष्यति तर्हि गन्तुं गमिष्यामि। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती शेषजाड्यापहा। शुक्लां ब्रह्मविचारसार परमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदाम् चाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। येनाक्षरसमाम्नाय मदिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। आगतेभ्यः सर्वेभ्यः मम नमस्कारान् विहरामि। सर्वे कुशलिनः स्युः इति मन्ये। एतावत् पर्यन्तं गत 19 वर्गेषु वयं संज्ञाः अधीताः। इत्संज्ञा सत्त्वादिकार्याणि लकाराणां विषये अपि किञ्चित् ज्ञानं प्राप्तवन्तः। इदानीं प्रक्रियायां वयं प्रवेष्टुं प्रयत्नं कुर्मः। सर्वेभ्यः मम निवेदनम् अस्ति यत् पूर्वे यत् पूर्ववर्गाणां वीडियो दृष्ट्वा यदि किमपि मनसि प्रश्नाः सन्ति चेत् तस्याः निराकरणं कृत्वा वर्गे आगच्छेयुः। प्रतिवर्गम् अहम् एकमेव विषयं स्वीकृत्य न वक्तुं शक्नोमि, यतोहि अस्माकं मार्गः बहु विशालः अस्ति। बहु विषयाः अस्माभिः स्वीकर्तव्याः भवन्ति। अतः वारं वारम् एकमेव विषयं स्वीकृत्य वयं पठितुं न शक्नुमः खलु। इदानीं गतवर्गे वयं लकाराणां विषये किञ्चित् अधीतवन्तः। तत्पूर्वं पाणिनीय धातुपाठे ये कति धातवः सन्ति ते कृपया वदेयुः। कति धातवः सन्ति? अन्म्यूट् भवन्तु सर्वे। ये जनाः वीडियो उद्घाटयितुं शक्नुवन्ति ते कृपया उद्घाटयेयुः। Namaste Mahodaya. More than 2000 dhatus are there. 3,000 धातवः सन्ति। Oh, 3,000. 3,000 adhika. I have just translated it to the Sanskritam. 3,000 धातवः सन्ति. Try to we'll make it an interactive session and we'll try to speak maximum in Sanskritam so that our bhasha abhyasa api bhavati. Astu. प्रयत्नं कुर्वन्तु सर्वे। अस्तु तर्हि 2,000 धातवः सन्ति। ते धातवः 10 गणेषु विभक्ताः सन्ति। धातूनां गणानां विषये कोऽपि वदति वा? के गणाः सन्ति? भवादि, Bhuvad, पदादि, जुहोत्,
जुहोत्यादि जुहोत्यादि दिवादि दिवादि स्वादि तुदादि रुदादि तनोदि तनादि तनादि क्रियादि क्रियादि चुरादि चुरा उत्तमम् आदित्यादि जुहोत्यादि दिवादि स्वादिरेव च रुदादिश्च रुधादिश्च तनुक्र्यादि चुरादयः. So that is how you remember the ganas. तर्हि गणानाम् इति गणाः पाणिनिना निर्मितः तस्य कः प्रयोजनं किं प्रयोजनं तस्य यदा वयं सार्वधातुकसंज्ञां किञ्चित् तस्मिन् लकारेषु रूपाणां निर्माणं कुर्मः तस्मिन् समये धातु कस्मिन् गणे भवति तद् दृष्ट्वा वयं तस्मिन् तस्य गणस्य विकरणप्रत्ययस्य योजनं कुर्मः. मनस्थि चिन्तयतु यत् केवलं सार्वधातुक ये लकाराः सन्ति तेषु एव अस्य गणविकरणस्य प्रयोगः भवति. In whether the dhatu belongs to adadi gana or bhuvadi gana or tudadi gana, it doesn't matter in the case of ardha dhatuka sangha, lakara. Okay, and foremost thing that vikara vikarana pratyaya comes only in the case of a kartari vachya. कर्तरि सार्वधातुक वाक्ये एव गण विकरणाः भवन्ति. यदा कर्मणि अथवा भावे भवति चेत् लकार गण विकरण प्रत्ययः न भवन्ति, केवलं यक् इति प्रत्ययः अविकरण प्रत्ययः आगच्छति. गम्यते यम् तद् यकारः यः श्रूयते सः यक् प्रत्ययस्य यकारः. ककारस्य इक् संज्ञा भवति, केवलं य यकारः एव तिष्ठति. तर्हि इदानीं सार्वधातुकम् इत्युक्ते किं भारती भगिनी वदति वा? लट् लकार लोट् लकार. आदौ सार्वधातुकस्य संज्ञा क्रियमाणा अस्ति खलु. किं नाम सार्वधातुकम् इति? यस्मिन् गणविकरणाः युज्यते सार्वधातुकं किम? What do you define by sarvadha? What do you mean by sarvadhatukam? तिंशित् सार्वधातुकम्. उत्तमम्. किं बुध्यते अनेन सूत्रेण? दीपक महोदय भवान् बोधयति किम्? तिंशित् सार्वधातुकम् इति सूत्रं किं बोधयति अस्मान्? दीपक महोदय अहं वक्तुं न शक्नोमि. सोमशेखर महोदय तिङ् इत्युक्ते महोदय तिङन्त प्रत्ययः शप् इत्युक्ते शित् शित् इत्युक्ते शत्रु प्रत्यय शानच् प्रत्यय. केवलं शत्रु शानच् वा? न महोदय विकरण प्रत्यय अपि भवति. यस्मिन् प्रत्यये तालव्य शकारस्य इत्संज्ञा भवति ते शित् प्रत्ययः. यस्मिन् प्रत्यये शकारस्य तालव्य शकारस्य इत्संज्ञा भवति यदा शत्रु शानच् श हश् शध्यै शध्यैन् एते प्रत्ययाः सन्ति ते सार्वधातुक संज्ञां प्राप्नोति. पाणिनि किं करोति? आदौ एकं, if there are two parts, he will define one part. So तिंशित् सार्वधातुकम् इति तेन उक्तम्. इदानीं सः किं करोति? आर्धधातुकं शेषः. एतान् विहाय ये अन्य प्रत्ययाः सन्ति ते सर्वे आर्धधातुक संज्ञकाः सन्ति.
So we have to remember only this Sarvadhatuk Pratyayas, and even if we don't remember the Ardhatuk Pratyayas, that will be good enough, because by default, which are not Sarvadhatuk are Ardhatuk. Okay? So, Teshu api lit lakarasya ting pratyayah तथा आशीर लिंग लकारस्य तिंग प्रत्ययः अपि आर्ध धातुक संज्ञकाः भवन्ति. सो सार्वधातुक तिंशित सार्वधातुकम अनेन सूत्रेण सर्वे तिंग प्रत्ययः सार्वधातुक संज्ञकाः भवन्ति एव. परन्तु पाणिनीय एक एक्सेप्शन दीयते यत् लिट् लकारस्य प्रत्ययः तथा आशीर्लिंग लकारस्य तिंग प्रत्ययः आद धातुकाः सन्ति. So this takes these two ting pratyayas out of the ting equation, and धातुभ्यः ये प्रत्ययाः युज्यन्ते ते शित् स्युः अथवा तिंग प्रत्ययः तथा कृत् प्रत्ययः एव भवन्ति. यदा वयम् आदौ पठितवन्तः धातुभ्यः चतुर्विधः प्रत्ययः विधीयन्ते. ते सनादि प्रत्ययः, कृत् प्रत्ययः, विकर्ण प्रत्ययः तथा तिङ् प्रत्ययः. इदानीं सनादि प्रत्ययानां विषये किञ्चित् अस्माभिः अधीतं. कोविदस्तरे णिच् प्रत्ययः, सन् प्रत्ययः, क्यच् काम्यच् प्रत्ययः एते. परन्तु इदानीम् अस्माकम् उद्देश्य केवलं तिङन्त पदानां निर्माणम् इति अनेन वयं केवलं तिङन्तानाम् एव विषये पठिष्यामः. परन्तु तस्मात् पूर्वं किं नाम कृत् इति अस्माभिः अपि ज्ञातव्यं भवति. So what is कृत् प्रत्ययः? Can anyone send me? कृत् प्रत्ययः. We have learned that before. कृत् प्रत्यय अहं वदामि. What is कृत्? पूर्वपदं धातोः भवति. उत्तरकृत् प्रत्ययः. What is a कृत् प्रत्ययः? You told कृत् प्रत्ययः भवति, परन्तु what is a कृत् प्रत्ययः? कृत् प्रत्ययः सुबन्तानां भवति. Krudantas are not pratyayas. Krudantas are the shabdas derived out of adding the krut pratyayas. कृत् प्रत्ययः सुबन्तास् सुबन्तं एव भवति. But Subantas are made by adding krut pratyayas to the dhatu. धातु What are krut pratyayas? If you say what are धातोः krut भावः भवति. But सुबन्तं एव. there is only one small what you say, the expression or definition you are all missing. Krudatinga iti नास्ति सः कृत् प्रत्ययः. पुनः एकवारं वदति भगिनी. यः तिङ् प्रत्ययः नास्ति सः कृत् प्रत्ययः. उत्तमम्. यः प्रत्ययः तिङ् नास्ति परन्तु धातुना सह उज्यते सः कृत् प्रत्ययः. कृदतिङ् इति सूत्रेण कृत् अतिङ्. कृद प्रत्ययः अतिङ् अस्ति. अनेन कृत् प्रत्ययः अस्ति. विशेष किञ्चित् नाम नास्ति. यः प्रत्ययः अतिङ् अस्ति या सन्ति ते कृत् प्रत्ययः, परन्तु धातुभ्यः एव विधीयन्ते. सो यदा प्रातिपदिकेभ्यः यदा विधीयते ते कृत् प्रत्ययः तेपि अपि कृत् प्रत्ययः भवेयुः, परन्तु धातुना सह कृत् प्रत्ययः भवन्ति. अथा प्रातिपदिकेभ्यः वयं सुओजस् ऐसे विभक्ति प्रत्ययः योजनं कुर्मः खलु. प्रातिपदिकेभ्यः वयं सनादि प्रत्ययः अपि योजयामः. तेषामपि तेभ्यः अपि नूतनानां धातूनां निर्माणं भवति. If we add sanadi pratyaya to a pratipadikam, we'll get nutana dhatu. Like I have given an example of putriyati, atmanam putram ichhati, one who desires son for himself or herself.
So putra plus kyach. Putriya, it is a new dhatu. So putriyati. Sa putriyati or sah putriyati, depending the gender. Who wants to beget a son? So gradually we are coming to the prakriya. So the dhatus we have added sanadi pratyaya, krut pratyaya, vikaran pratyaya, and ting pratyaya. So our focus now will only be on the vikarana pratyaya and ting pratyayas, because we are going to form tigantas. Tigantanam nirmanam vayam kartum prayatamahe. Okay, so we have all gone through this. There are 10 dhatus, and each there are 10 ganas, right? As my friend Keurji has told. So Vadi, Adadi, Juhotyadi, Divadi, Swadi, Tudadi, Rudhadi, Tanadi, Kriyadi, and Churadi. प्रत्येकस्य गणस्य एक गण चिन्ह भवति. सह चिन्ह गण विकरण इति नाम्ना ख्यातः. धातु प्रत्ययो मध्ये यत् पतति सह विकरणम्. The pratyaya which comes between a dhatu and a ting pratyaya is called vikaranam. Dhatu तथा ting pratyayo madhye yat patati sah vikaranam. Pratyekasya ganasya ganachinha rupena vikaranaha diyante. तर्हि अत्र पश्यन्तु, वादिगणस्य यदा धातु अस्ति चेत् तस्य विकरण प्रत्यय भवति शप्. अदादिगणस्य शप् भवति परन्तु लुप् भवति, लोपो भवति. जुहोत्यादिगणस्य विकरण अपि शप् परन्तु तस्य श्लू भवति. श्लू इत्युक्ते लोपः एव. दिवादिगणस्य विकरण भवति शन्. स्वादिगणस्य श्नु. उदादिगणस्य श. वृद्धादिगणस्य श्नम्. तनादिगणस्य उ. क्रियादिगणस्य श्ना. चूरादिगणस्य णिच् प्लस श. By default, Panini has not given any Gana Vikarana for Vadigana and Churadigana. So by default, Sutram Kartari Shap Anena Sutrena, default Vikarana Pratyaya Shap Eva Bhavati. So first we have learnt about the ting pratyayas, which are sarvadhatu and ardhatu pratyayas. 4 lakar pratyayas, lat, lot, vidhiling, and lang. 4 lakaras, the ting pratyayas of 4 lakaras are sarvadhatu ting pratyaya, and balance all 6 lakar pratyayas or ting pratyayas are ardhatu pratyaya. And for the krut pratyayas or vikaran pratyayas, which are shit, shakarasya itsanya bhavati, te pratyayah shit pratyayah तथा सार्वधातुक संज्ञकः. अवगच्छन्ति वा? एतावत् पर्यन्तं शङ्का अस्ति? आर्धधातुक प्रत्ययः आर्धधातुकं शेषः. अनेन सूत्रेण ये प्रत्ययः सार्वधातुक संज्ञकाः न सन्ति ते सर्वे आर्धधातुक संज्ञकाः सन्ति. तथापि अनेन सूत्रेण सर्वे तिङ् प्रत्ययः अपि सार्वधातुक संज्ञकाः भवन्ति एव. अत्र पश्यन्तु, तिङ् प्रत्यय तिङ्क्षित् सार्वधातुकम् इति लिखितमस्ति. अनेन सर्वे तिङ् प्रत्ययः
सार्वधातुकः एव भवेयुः इति अत्र निर्दिष्टमस्ति। परन्तु अत्र पाणिनिना किम् उक्तं, लिट् च तथा लिङ्गाशिषि एताभ्यां सूत्राभ्याम् एतयोः द्वयोः तिङ् प्रत्ययः आर्धधातुक संज्ञकाः भवन्ति। तश्लकारः इति कथ्यन्ते। गतवर्गे अस्माभिः तेषां प्रयोगः कुत्र भवति इति अस्माभिः दृष्टम्। एतस्मिन् कापि शङ्का अस्ति वा लकाराणां प्रयोगं विषये? न महोदय। तर्हि अद्यतनविषयस्य प्रारम्भं कुर्मः। तर्हि यदा लकारः भवति तर्हि लकारः आदौ किं बोधयति? अद्यतन सूत्रं भवति लः कर्मणि च भावे च अकर्मकेभ्यः। लः कर्मणि च भावे च अकर्मकेभ्यः लकारं किं सूचयति इति अत्र अनेन सूत्रेण उक्तमस्ति। यदा कर्तरि वाच्ये भवति अथवा कर्मणि वाच्ये भवति अथवा भाववाच्ये भवति, भवन्तः सर्वे जानीयुः, वयं कर्तरि वाच्यं तथा कर्मणि वाक्यं तथा भाववाक्यानां विषये आदौ पठितवन्तः। यदा कर्तरि वाच्यमस्ति तस्मिन् समये यथा मया उक्तं गणविकरणः भवेयुः। कर्तरि वाच्ये एव सार्वधातुके। अत्र depending on the dhatu, whether the dhatu is akarmak or a sakarmak, the lakara will tell what does it follows rather. If the dhatu is sakarmak, balakah shlokam pathati, pathati pat iti dhatu pathati iti lakara rupam, lat lakare. Atra कर्तृवाच्य अस्ति वाक्यं कर्तरि। अस्मिन् सन्दर्भे लट् लकार बालकं बोधयति। बालकः इति कर्ता, कर्तारं बोधयति। In the कर्तरि वाच्य lakara always denotes the karta, and balakena shlokah pachyate. In the कर्मणि वाच्य lakara always denotes the karma. श्लोकः पठ्यते, बालक के द्वारा श्लोक पढ़ा जाता है। पहला क्या था? बालक श्लोक पढ़ता है। बाद में क्या? यहाँ पर बालक इंपॉर्टेंट है। हाँ, बालक, एक निमिषम। बालकः अत्र मुख्य अस्ति। कः पठनं करोति इति, परन्तु अत्र श्लोकः पठ्यते, तत्र श्लोकस्य मुख्यत्वं भवति। The importance of a karma padam is more. Just a moment, please. So अत्र पश्यतु, लट् लिट् लुट् लेट् लोट् लङ् लिङ् लुङ् लृङ् एतेषां दश प्रत्ययानां सामूहिक नाम लकारम् अस्ति। Lakara is nothing but the name of a ting pratyaya. Here we called lakarasya sthane ting pratyayah vidhiyante. Lasya iti sutrena. Lakarasya sthane agacchati. Tarhi katham vayam janimah yat लट् लकारस्य तिङ् प्रत्ययः अस्ति सन्ति वा लुट् लकारस्य तिङ् प्रत्ययः सन्ति? केवलं ल इति अवशिष्यते। गम प्लस ल इति अवशिष्यते। तर्हि ल लकारः कस्य लकारस्य बोधनं कारयति? तर्हि एतेन कारणेन आदेशाः भवन्ति।
लट लकारस्य स्थाने ये प्रत्ययाः विधीयन्ते तेषां नाम भवति लडादेश तिङ् प्रत्ययः। लडादेशः, लट् आदेशः लडादेशः। लुट् लकारस्य स्थाने ये तिङ् प्रत्ययाः विधीयन्ते तेषां नामानि भवन्ति लुडादेशः। तद्वदेव लिडादेशः, विधिलिङ्गादेशः एतावत् भवन्ति। Because if you know, just a moment, I would like to share one thing. Can you see that white blank screen? आं महोदय दृश्यते। So in the Sarvadhatuka Prakriya, the laka pratyayas directly cannot be added to a dhatu. So first will be, if I take as a gacchati iti rupam maya nirmanam kartavyam bhavati. Very gacchati iti maya svikartavyam. Tatra dhatuhu kim bhavati? कः धातु भवति? गम्लु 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 धातु। गम इति धातुः, गम्लु धातु तदनन्तरं तस्य इत् संज्ञा भूत्वा गम इति धातु भवेत्। गच्छति इति कः लकारः? लट् लकारः तर्हि प्रथमपुरुष एकवचनं। lat, gum plus lat. The first step is this, gum plus lat, or the second step rather, because the first step will always be the dhatu sanya. Vadayo dhatavaha. First step will be vadayo dhatavaha, because we are adding these pratyayas to dhatus only. So first we have to know that particular shabda what we are using is a dhatu and not pratipadik. So first step is most always the dhatu sanya. Vadayo dhatavaha or sanadantya dhatavaha, depending on what you have taken. So here lat iti likhitam asti. Atra kasya it sanya bhavati vadantu. उपदेशे janunasika it, so ang will go away. Halantiyam it also will go away. Okay. केवलं ल इति तिष्ठति खलु? अविशिष्यते। आम्। तर्हि अत्र गम अपि लोट् लकारे अपि भवति। तत्र किं तिष्ठति? तत्र अपि तत्रापि ल एव तिष्ठति लकार एव खलु? यदा प्लस लङ् इति अस्ति, तस्मिन् किं तिष्ठति? लकारः एव तिष्ठति, अवशिष्यते। तर्हि सर्वत्र लकारः एव तिष्ठति। तर्हि गम प्लस ल, तर्हि कथं वयं जानीमः तर्हि किं येषां प्रत्ययानां योजनम् अस्माभिः करणीयम्? Here comes the adeshah, ladadeshah, lodadeshah, langadeshah, vidhilingadeshah, dronadeshah. So just by going to these adeshas, we know that we have to follow, because if we want to use the lat lakara, so we have to follow that lat lakarasya ting pratyaya, not lot lakarasya ting pratyaya. Because
there will be a sutram called lasya. Lasya is a adhikar sutram. Lakarasya sthane. Lasya sutram lakarasya sthane ting pratyayana vidhanam karoti. Lasya sthane ting bhaveyuhu. परंतु कस्य स्थाने केषां प्रत्ययानां प्रयोगः अस्माभिः करणीयः स न वदति। तर्हि तेन कारणेन लट् लकारस्य यदा योजनं कुर्मः तर्हि लडादेश तिङ् प्रत्ययानां योजनं कुर्मः। लोट् लकारे कुर्मः चेत् लुडादेशस्य तिङ् प्रत्ययानां प्रयोगं कुर्मः। अवगम्यते वा सर्वे? So now what we are coming back again to kartari, karmani and bhave. Lakarah किं बोधयति? यदा धातुः सकर्मकः अस्ति अत्र लकारः कर्तरि वाच्ये कर्तारं बोधयति, कर्मणि वाच्ये कर्म बोधयति, कर्मपदं कर्मपदं बोधयति। परंतु यदा धातुः अकर्मकः अस्ति, यदा फलं पतति इति लिखितम्, पत इति धातु अकर्मकः। So Bhave. what does it, because it cannot have a karmani prayoga, Bhave. there is no karma only, ओके and when they have a bhave prayoga, क्रियायाः भावः प्रदर्शयति खलु धातु, क्रियायाः भावः। सो फलेन पत्यते, अत्र पत्यते इत्येव अत्र निर्दिष्टम् अस्ति। लकारः केवलं पत्यते इत्येव दर्शयति, भावः एव, कर्तारं नास्ति, अत्र कर्मपदं तु नास्ति एव। तर्हि अकर्मक धातुभ्यः लकारः केवलं क्रियायाः भाव अथवा भाव बोधयति, तथा निश्चयेन अकर्मक धातुभ्यः यदा कर्तरि वाच्य अस्ति तर्हि कर्तारं बोधयति। फलं पतति, फलेन पत्यते। So phalam patati, in that case patati defines the phalam, kartaram. And in the patyate, phalena patyate, patyate defines only the kriya, not the karma, not the karta. Only the falling. Only the falling, patyate. अच्छा That is why in the bhave prayoga, we only take the prathama purush ek vachan rupam. We don't have prathama purush bahuvachan rupam, madhyam purush bahuvachan rupam. It doesn't have in the bhave prayoga. Only pratham purush ek vachan rupam. So phalani api patyate. Phalani patanti, phalani patyate. महोदय अत्र अत्र तृतीया विभक्ति न आगच्छति वा? फलानि इति फलानि, बहुवचने। फलानि पद्यन्ते एव भवति। फले फले अथवा अत्र फलैः फलैः पत्यते, फलैः पत्यते। धन्यवादः, फलैः पत्यते। आम्, धन्यवादः। Now everyone understand the kartari, karmani and bhave. What does lakara means in this thiri vachyam? We call it active voice and passive voice in English. Understood everyone? Shanka अस्ति वा? न अवगतम्। अस्तु, अत्र पश्यन्तु, यत्र दृश्ये इति कर्मणि, अत्र कर्मणि प्रयोगः अस्ति। लकारः क्रियायाः कर्मपदं बोधयति। बालकेन पुस्तकं पठ्यते, पुस्तकं, the emphasis is on the pustakam and not balakena. So aham atra drishye,
even if I like drishye, tena aham drishye, I am important. Aham drishye, I am the karma Oh. padam here. Okay. भावे प्रयोगः सप्रयोगः यत्र क्रियायाः भावं बोधयति लकारः हस्यते हासक्रिया पठ्यते पठनक्रिया तत्र कः कर्ता न ज्ञायते केवलं हस्यते इति लिखितमस्ति चेत् क्रियायाः कर्तारः कः के वयं न जानीमः. So when the dhatu, it all depends on your choice to express whether you want to use a kartari form or a karmani form or a bhave form. Based on this, the dhatu and the dhatu you choose, whether it is akarmaka or a sakarmaka, the lakara will show different items, whether in the karta or a karma or a bhava. And why this is important, we will gradually come and understand why it is been done so. एतावत् पर्यन्तं कापि शङ्का अस्ति वा? न अवगतं महोदय. अत्र संक्षेपेण पश्यन्तु. धातोः पदयोग्यताम् आश्रित्य परस्मैपदं वा आत्मनेपदं वा उभयं वा भवति. यदि धातुः परस्मैपदी भवति चेत् परस्मैपदिनः प्रत्ययः भवन्ति, आत्मनेपदिनः भवन्ति चेत् आत्मनेपदी प्रत्ययः भवन्ति. लट् लोट् लङ् विधिलिङ् लकारेषु गणविकरणाः भवन्ति. Why these ganavikaranaha? Because these are all sarvadhatuk lakaras. I have already explained before, the ganavikarana comes only in the case of a sarvadhatuk lakaras in the kartari vachya. So lut, lung, lung lakareshu lakara vikaranaha bhavanti. Lit ashidling lakarayoh vikarana nasti. So even in case of kartari, but in the case of ardha dhatuk lakaras, so sarva dhatuk lakaras, 4 lakaras only, lat, lot, lung and vidhiling. In that case, the parasmepadi, atmanepadi bhavanti and gana vikaranaha bhavanti. Shap, shan, shna, shnu, sha, depending on the gana, the dhatu belongs. And ardha dhatuk lakareshu lakara vikaranaha bhavanti. What are the lakara vikaranaha? We have already learned before. Can anyone tell me? Lakara vikaranaha. Shab, shab. These are gana vikarana. We We have already. Tiptas Kinchit uchchahi vadatu bhagini. tiptas ji. लट् लोट् लङ् विधिलिङ् सार्वधातुकलकाराः एवं वा? न गण भवादि No. Bhavadi ganasya shap vikarana asti. तप् तथा क्रियादि गणस्य श्ना विकरणम् अस्ति, परन्तु गणस्य विकरणम् अस्ति. लकारस्य विकरणः नास्ति. सेकेंड एंड थर्ड गण. So when we say lakara लोपः भवति vikarana, महोदय. syatasi lutoho, we have learned that. Syatasi lutoho, sya and tas. So in the rut lakar and rung lakar, there is a lakara vikarana pratyaya called sya, and the lut lakara tas. And in the lung lakara, there is a vikarana called chli. Okay. Then chli will have a sichadesha. It's a different vishaya. But these are the lakara vikarana pratyaya. They will come because if you make a gamishyati rupam, pasyati, you can find sya here. Right? That sya, where does sya comes from? It is a balakaha gamishyati. Iti kartari vachya eva asti.
परन्तु स कुत्र आम्। कुतः आगच्छति? This is not a gana vikarana pratyaya, this is a lakara pratyaya, lakara vikarana pratyaya. लकारप्रत्ययः So in the lut lakaraha balakah ganta ta asti श्रूयते खलु अन्ते ता कुतः आगच्छति? तास् इति विकरण प्रत्ययः। करणप्रत्ययः लकारप्रत्ययः अस्ति किल? लकार प्रत्ययः, लकार विकरण प्रत्ययः। लकारविकरणप्रत्ययः अस्तु। So we have to identify between a gana vikarana pratyaya and lakara vikarana pratyaya. Understood? लकारः पुनरेकवारं भावे वदतु महोदय। पुनः कः प्रश्नः? प्रश्नः कः अस्ति महोदय? लकारः विकरणप्रत्ययः लकार विकरण प्रत्ययानां विषये अस्माभिः पूर्वमपि पठितमस्ति। लकारः यदा स्यत्यासि लृ लुटोः इति सूत्रेण रट् लकारस्य तथा रङ् लकारस्य स्य इति लकार विकरण प्रत्ययः भवति। स्य यथा पा प्लस् स्य प्लस् ति पास्यति इति रट् लकारे भवति। So sya is not a gana vikarana, but lakara vikarana pratyaya. Similarly, for lut lakara, it will be a ta or tas pratyaya. And for lung lakara, there is a pratyaya called chli. Chli lungi iti sutrena, chli iti pratyayasya vidhanam bhavati. So we are not concerned about these pratyayas now. I have just given you for the sake of your knowledge. We are focusing on sarvadhatuk lakaras, post, lut, lot, lung, and vidhini to start with. So as you all know, in the lakare the bhave tatha karmani asti chet sarvatra atmanepadi pratyayaha eva bhavanti. So there is no parasmepadi pratyaya in the karmani and bhavavachya. Balakena gamyate, balakena shlokaha pathyate, tyati taha anti nasti, te ante. Atmanepadi pratyaya eva bhaveyuhu. Lat sarvadhatuk lakaraha santi. लट लोट लंग विधिलिंग लकारेषु यक प्रत्ययस्य विधानं भवति। गम्यते, श्रूयते इति, खाद्यते इति, यक इति श्रूयते, यकार श्रूयते। सार्वधातुक प्रत्ययेषु लुट् लंग लुंग रृंग लकारे लकार विकरणः भवन्ति। लिट् आशीर्लिंग लकारयोः विकरणः न भवति। Just keep this in mind. When you are doing, for the time being, we are just focusing on the kartari sarvadhatuk prakriya. But these are the whole gamut of the prakriyas. So for your knowledge, I have told you about this. Okay. We are now focusing only in the sarvadhatuk, means lat, lot, lung, and vidhiling lakaras and kartari vachya. Okay. इदानीं यदा सूत्रं वयं पठिष्यामः तर्हि सूत्रेभ्यः किं किं वयं ज्ञातुं शक्नुमः। यथा कानिचन सूत्राणि केवल संज्ञा सूत्राणि सन्ति। यथा अदेङ्गुणः, अत् एङ्, ये वर्णाः सन्ति ते गुणसंज्ञकाः सन्ति। अ, ए एंड ओ गुणसंज्ञा भवेत् इति पाणिनिना उक्तम्। So wherever in the Panini Ashtadhyayi you can find the Gunakaraniyam, yadi kevalam varnanam sthane akarah ekaraya ukarayoh uyojanam bhavet. Etan vihaya anyat kimapi varnaha anyat kopi varnaha na bhavati. So there are some sutras which are Sanya sutras. We have already
done that in the past, like Vruddhi Sanya. So these are Vruddhi Rechi or Vruddhi Radech. Vruddhi Radech iti Sanya Sutra. At, H, A, I and O. Whatever you are telling that this will be there will be a Vruddhi. So the particular varna will be replaced by any of these varna. A, I and O. So this is Adingunaha iti Sanya Sutra. Now Vidhi Sutrani. There are some sutras which will tell you to do something. So Sarvadhatuk Ardhatuk Ayoho. There is a sutram. There are Sarvadhatuk Ardhatuk Pratyaya Pare Kim Bhave. So this sutram tells that if the Ardhatuk or a Sarvadhatuk Pratyaya Pare Bhavati Chet Gunakariniyaha. So Sarvadhatuk Ardhatuk Ayoho Anena Sutrena Guna Bhavati iti sutram bodhayati. परंतु गुणवृद्धि कुत्र करणीयः इति न बोधयति. केवलं सार्वधातुक आर्धधातुकयोः इति लिखितमस्ति. तस्मात् पूर्वं मिदेर् गुणः इति एकं सूत्रमासीत्. Just before that there is a sutra called मिदेर् गुणः. मिद धातु को गुण होता है, तो वो गुण शब्द को मैंने अनुवृत्ति लेकर के सार्वधातुक आर्धधातुक में लगा दिया. सार्वधातुक आर्धधातुक प्रत्यय परे गुण भवति. परंतु कुत्र करणीयः इति न लिखितम्. अत्र परिभाषा इति सूचयति. कुत्र गुणकरणीय कस्य स्थाने नाउत सूत्रं कम्स इको गुणवृद्धिः. यत्र यत्र गुणकरणीयम् इति कथ्यते तत्र कुत्र करणीयः यत्र विधानं न भवति तत्र सर्वदा इकस्थाने गुणवृद्धि भवेत्. केवलम इकस्थाने, इक के स्थान में गुण और वृद्धि होनी चाहिए. ये बाय डिफॉल्ट सूत्र है. विधि सूत्र कोई एक जगह पर काम आता है, लेकिन संज्ञा सूत्र और परिभाषा सूत्र हमेशा काम आते हैं. जब सार्वधातुक आर्धधातुक को गुण करना है, वो बोल देगा, वो पर्टिकुलर लिमिट कर देगा, वहीं पर गुण करना है. बट गुण क्या होता है और परिभाषा गुण किसको होता है, ये सूत्र हमेशा चलेंगे सभी जगह. दिस इज अ यूनिवर्सल. केयूर महोदय प्रश्न. भवान् एक शब्द प्रयुज्यते अनुवृत्ति इत्यस्य कः अर्थः? अनुवृत्ति उपरितः यदा कोऽपि सूत्रम् अस्ति तद् पाणिनि किं करोति. So there is that he doesn't repeat everything. So when he tells something, then for example here only, so midere gunaha. So there is a we called vid dhatu ko guna hota hai. Now he doesn't repeat guna every time. So by default the following sutrams default gets the anuvritti of the guna till the time he doesn't change. So sarvadhatuke ardhadhatuk pratyayo pare guna bhavati. That guna we have taken from the sutra, 2 sutras before. Mider gunaha. तो सार्वधातुक आर्धधातुकयोः एव लिखितमस्ति अत्र सूत्रे. परंतु किं करणीयम् इति अस्माभिः तस्मात् पूर्वे ये सूत्राणि सन्ति तस्तेभ्यः एव ज्ञायते. यदा तृतीयस्य अध्यायस्य पूर्वं प्रत्ययः इति विधानं करोति. All now that all will be told are called pratyayas. So this is a adhikar sutra. And then there is a dhatoho.
then all these pratyayas will be connected to dhatuhu only. And there will be a sutram called Angasya. So whatever is told after that will be related to Angasya only. So he tells one time, Anuvrutti will be limited to maybe 5, 10, 15, 20 sutras. And but Adhikara, it may be converted to maybe a 3 to 4 adhyayas also. Okay, he had a huge repercussions. So Sanya, Paribhasha and Vidhi avagamyate khalu. Etasmin shanka nasti. Understood this? What does a sutra says? Yada vayam janimah ting pratyayah atmanepadi api bhavanti parasmipadi api bhavanti. Anudattangita atmanepadam anena sutrena yasmin dhato kakarasya itsanya bhavati तथा अनुदात्तः स्वरस्य इत्संज्ञा भवति तस्मात् आत्मनि पत्नी प्रत्ययः विधीयन्ते शिंग स्वप्ने एध वृद्धौ. सो अत्र एध इति लिखितमस्ति. हकार परे अनुनासिक अकार अस्ति, सः अकार अनुदात्त अस्ति. So there is an underline before under the anunasika akara edha vruddhau. So that anunasika anudatta akara gets its sanya. Atmanepadi bhavati. So Eda that will be an avashishyate. atmanepadi bhavati because of the anudatteta. Or it can be gakarasya itsanya yada shing swapne gakarasya itsanya bhavati to shete shayate sherate atmanepadi pratyaya bhavanti. Ding dayate ding dayate dayate dayante. So now what is said, Swarita inta kartrubhipraye kriyaphale. Inta upari vayam drashtavantaha nyakarasya itsanya bhavati chet atmanepadi. Atra nyakarasya itsanya bhavati chavargasya panchamavarva cha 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 nya. Yada tasya itsanya bhavati athava tu yasya anunasikasya swarasya itsanya bhut सस्वरः स्वरित स्यात्. स्वरित मतलब ऊपर में डंडी दिया. तर्हि सह धातुः उभयपदी प्रत्ययः भवन्ति प्राप्नोति. स्वरित इति कर्तृभिप्राये क्रियाफले. Now what does that mean, कर्तृभिप्राये क्रियाफले? When you have both atmanepadi as well as parasmai pratyayas, there is a question where to use when, where to use what pratyayas, right? Putra parasmai padinaha prayogam kurmaha, putra atmane padinaha kurmaha. Manasi asmakam prashnaha स्युः. परंतु अत्र आत्मानं कृते किमपि करोति. माता पचते. केवलम आत्मानं कृते करोति, अन्येभ्यः न. तर्हि पचते. परन्तु सर्वेषां कृते करोति चेत् माता पचति. माता पचति. परस्मै अन्येषां कृते करोति. माता पचते आत्मनं कृते करोति चेत् आत्मनेपदी प्रत्ययः. परेषां कृते करोति चेत् परस्मैपदी प्रत्ययः. So if the work is done for someone else, including me, so others are also getting benefited. So these are called parasmi. This is happening only in case of ubhayapadi dhatu. Mind that, not all.
those by default have a parasmaipadi pratyayas, and there are dhatus which by default has an atmanipatiya. It doesn't mean that I am doing for myself or someone else. Only in case of a ubhayapadi dhatu, this is happening. Keep this in mind. Like shete, if I am saying shete, balakaha shete, so that the sleeping, the kriyayaha phalam kartaram eva gacchati. Balakah eva tasya phalam prapnoti khelu. Atmanipadi pratyayah. So, एतावत् पर्यन्तम् अवगतं खलु? आं महोदय प्रश्नाः सन्ति चेत् पृच्छेयुः। अन्य कोऽपि यदि स्वेषां मुखान् दर्शयन्ति चेत् मम कृते किञ्चित् सौभाग्यं भवति। So I want to make this class a very informal class. lively. So, like we are doing a talking. It is not a webinar. Yeah. Like you have in Vyoma. So we'll just exchange our ideas, and by your facial expression, I can understand whether you understanding or not. That is why I am requesting you time and again. Okay? Mahodaya, screen के उपरि only गच्छति यत् अस्तु अस्तु। नोट्स पे नहीं आया। गम धातु लिख। इदानीं सम्यक् अस्ति वा? आं महोदय। So, and sheshat kartari parasmaipadam. So, first anudatangita atmanepadam. Swaritahita kartrabhipraye kriya phale ubhayapadi pratyayaha and sheshat kartari parasmaipadam. So, if dhatu is not it, please don't mark in the expressions. Okay, I have to reset. So, and Swarita it, and what other left? Can anyone tell me? Swarita, we have covered Swarita, we have covered Anudatta. So what type of swar left? उदात्त Udatta. So if dhatu, the anunasik swara is Udatta or Udattetaha, then it will be a Parasmaipadi dhatu. Parasmaipadi Pratyayaha. उदाते अदाते पे क्या? Udattetaha. Udatta swarasya it's इडागम इडागम भवति। हाँ, तत्र यकार नकारस्य संज्ञा नास्ति, तत्र परस्मै प्रत्ययः भवति। अस्तु? यथा अस्माभिः पूर्वं चर्चितं विकरण प्रत्ययानां विषये, प्रकृति प्रत्ययोः मध्ये यत् पतति तद् विकरणम्। प्रकृति एंड प्रत्यय के बीच में जो आता है, जो बैठता है, उसको विकर्ण कहते हैं। तो हमेशा बीच में बैठता है। सो देयर आर गण आश्रित्य गण विकरणाः सन्ति। शप श्न श्ना उ आदयः। लकार आश्रित्य विहिताः। लुट् लकारस्य तास्, लुट् लकारस्य स्य, लुङ् लकारस्य सिच्। So now the sutrani which are defining the Gana Sutras or the Gana markers, as we say, markings, it defines that the dhatu belongs to this Gana. Kartari Shap or Bhavadi,
For adadi, there is no vikarana pratyaya as such. There is sub, but that's a lopo bhavati. So adi prabhutibhya shab. Then jhotyadi bhya shlu. In the both cases, there is a shab vikarana pratyaya, but it gets deleted or lopaha bhavati. Divadibhya shan. Swadibhya shnu. Rudadibhya shaha. Rudhadibhya shnam. Tanadibhya uhu. Kriyadibhya shna. Churadibhya nich and shah. U pratyayam vihaya atra tanadibhya u लिखितमस्ति. U प्रत्ययः एव आवत् आर्ध धातुक प्रत्ययः अस्ति. सर्वे विकर्ण प्रत्ययाः सार्वधातुक संज्ञकाः सन्ति. अस्तु. Because it is not a shit pratyaya, it is Tanadi dhatu. आर्ध धातुक प्रत्यय. तनादि धातुः तनादिभ्य उः. एव आर्धधातुः तनादिभ्य उः. You are seeing that particular markings and you are done primaries and reset, or shall I reshare it? It's okay, Mahodaya, we are able to see. Okay. Afterwards, when you post it, you can do that. If you touch the screen, sometimes these things happen. So ting pratyayah yatha uktam lakarasya sthane ting pratyayah vidhiyante. Lasya iti sutrena. Lasya iti adhikara sutram asti. Lakarasya sthane ting pratyayah syuh. Tari tiptasji yat all I've explained. So gam plus lat. lat is संज्ञा भूत्वा केवल लकार एव अवशिष्यते. ल इति अवशिष्यते. लस्य स्थाने तिङ् प्रत्ययानां विधानं भवति. लडादेशः भवति. लडादेश तिङ्गः. So लट् लकारस्य तिङ् प्रत्ययानां विधानं भवति. So लस्य स्थाने तिप्तस्य सिप्तस्थ विपस्मस्तातां च था सातां त्वं इट् वहिमहि. So there are 18 pratyayas. These are the basic pratyayas which are replacing the lakara itself. Dash lakaraha santi tesham sthane tik pratyayah agachanti. Lata iti sthane la eva avashishyate. Lasya sthane ting adesha bhavati. Ladadesh tingaha iti bhavati. Lit lidadeshting, lut ludadeshting, lut ludadeshting इत्यादयः. अवगम्यते खलु? आं महोदय. लट लोट लंग तथा विधिलिंग लकाराणां प्रत्ययः अथवा तिङ् प्रत्ययः सार्वधातुक संज्ञकाः सन्ति. अन्येषां लकाराणां प्रत्यय तिङ् प्रत्ययः आर्धधातुक संज्ञकाः सन्ति. Now he gives a sutram called लह परस्मै पदम. लकारस्य स्थाने ये तिङ् प्रत्यय विधीयन्ते ते सर्वे परस्मै पदिनः स्युः. First he says लकारस्य स्थाने ये प्रत्ययाः विहिताः ते सर्वे सार्वधातुकाः स्युः. परस्मैपदी संज्ञकाः स्युः. So by default he says whatever thing pratyayas are attached with the dhatu are parasmaipadi. But as we have already seen in the past, what is the shaili of Panini? He defines something first and says balance as other. So out of the 18, he said, first he says all 18 are ting parasmaipadi pratyayas. Then he says starting from ta, ending with mahing, tang, tanganam atmane padam, tang pratyayah, tang pratyahare ye pratyayah vidhiyante, te atmane padinaha bhavanti. Tanganam atmane padam.
Avagम्यते खलु? We have Mहोदय. already covered this in the past and Mहोदय. again revising everything, so we have refreshing memories. So there are krut pratyayas called kwasu and kanach also you can see in this. You might, this is just lit lakarasya sthane pratyaya santi. So I just mentioned this. So out of these pratyayas, tingas trini prathama madhyama uttamaha. So out of these things, first three are pratham purusha, madhyam purusha and uttama purusha. Okay. Prathama, madhyama, uttama sanyakaha santi. Then he goes sideways. Tani ekvachanam, dvivachanam, bahuvachanam, bahuvachanam bhavati. Tani trini. All he balances 3 in the group of 3. First he defines the horizontal, then he defines the vertical. Ekvachana, dvivachana, bahuvachana. Oh, this is vibhaktischa iti sutram asmapi purvam api patitam. Kutra patitam manasi asti va? Vibhaktischa iti sutram asi. Kutra patitam? सुप्रत्यय यदा पठितं तत्समये Kasmin samay? सुप्रत्यय यदा पठितं हाँ, ना, परंतु सामान्य रीत्या एका प्रक्रियायां पठितं. विभक्तिषु विभक्तिश्च वचनेषु इत संज्ञा प्रकरणे आम् महोदय. भवन्तः जानन्ति वा? न विभक्तौ तु स्मः. अलन्त्यम् इत् न विभक्तौ तु स्मः. अनेन सूत्रेण सुप् प्रत्ययः तथा तिङ् प्रत्ययः विभक्ति संज्ञकः भवेयुः इति पाणिनिना उक्तम्. Now what he says, madhyama purusha is yushmad upapade samanadhikarane. Even if he says, even if tvam gacchasi, even if you mention tvam or anuktam uktam cha. So if you say or even if you don't say, it always means madhyam purusha. Gacchasi. Or similarly, now he comes a asmat uttamaha, gacchami. Even if I say aham gacchami or I don't say aham, it always means aham gacchami. Asmat upapade. So the first row is covered by, starting from the lower bottom, lower portion is covered by uttama purusha. Middle portion is covered by madhyam purusha, and all that top portion except yushmad asmad bhinna shabdaha, except the yushmad and asmad shabda, ye shabdaha bhavanti, sarve shabdaha tatra agacchati. Pratham purusha. Sa sarvanama api bhavet, balakaha praninaha bhavet, बालिका भवेत्, शिक्षकः भवेत्, भवान् अपि भवेत्. भवान् शब्दस्य प्रथम पुरुषे अपि भवति खलु? आम् महोदय. भवान् गच्छतु, भवान् गच्छति, त्वं गच्छसि. Meaning is the same. If I am addressing to you, there is two way of saying त्वं गच्छसि, Bhavan gacchati, not gacchasi. Even if I am talking to you, madhyam purusha, but when I am using bhavan, it is always pratham purusha. So don't make that mistake. Bhavan gacchasi kim? No. कुतः कारणात् इति सा Ka prashna, your mother? भवान्, why it is always prathama purush? Any reason Because or it convention? No, not convention. It is not belonging to asmad or yushmad. It is third always. Whatever is not belonging to ashmad and yushmad, it always comes in the pratham purusha. Okay. So
When you are using tvam, means it madhyam purusha gacchasi. But I am not using tvam. I am using bhavan. So it cannot be in the madhyam purusha or in the uttam purusha. It will always be in the pratham purusha. Okay. Even if I want to mean the same person. शेषे प्रथमः अश्मत् युष्मदयोः विहाय ये शब्दाः भवन्ति सर्वे अपि प्रथमपुरुषः एव भवन्ति। तिङ् प्रथमपुरुषस्य तिङ् प्रत्ययस्य विधानं भवति। अवगच्छन्ति वा? एतावत्पर्यन्तं शङ्का नास्ति? न महोदय, अवगतम्। अवगतम्। इदानीं वयं प्रक्रियायां प्रवेष्टुं प्रयतामहे। आदौ यदा प्रक्रियायां वयं प्रवेशं कुर्मः, अस्माकं मनसि का विवक्षा इति अस्माभिः द्रष्टव्यम्। यथा मया पूर्वं लिखितं गच्छति इति अहं वक्तुम् इच्छामि। लट् लकारे मम विवक्षा अस्ति, तथापि तस्मिन्नपि च कर्तरि वाच्ये अहं वक्तुम् इच्छामि गच्छति इति। तर्हि गच्छति आदौ धातोः चयनं। धातोः चयनं गम अथवा गमृ गतौ इति धातुः स्वीकुर्मः। गमृ इति तत्र इत् संज्ञा कृत्वा यत् पदं न यत् शब्दः अवशिष्यते इति गम इति। तस्मात् परं यदा सत्वादि चत्वारि कार्याणि भवन्ति तानि करणीयानि। यदा सत्वादि कार्याणि न प्राप्नोति चेत् त्यक्तव्यानि। Does anyone remember what are the satvadi karyani we have done after the it sanya? प्रथमं सत्वं, नत्वं, उपदादीर्घः and नुमागमः। उत्तमम्। सूत्रं मनसि अस्ति वा? धात्वादेः शः सः इति प्रथम सत्वर्थार्थे, नो नः इति नत्वर्थार्थे, दितोनुं धातोः इति नुमागमार्थे, अनन्तरं उपधादीर्घ तु अहं न जानामि, विस्मृतवती। अस्तु अस्तु, धन्यवादः। So please do keep this in mind. So at every time we are selecting a dhatu, we have to first do the it sanya. Then if there is a satvadi karyani like ononaha, dhatvadesha saha, iditonum dhatoho, athva ubadhayancha. The four sutrani, if there is a bhavati chet, tatsya yoga karaniya. For example, if I take a dhatu called aniya prapane, anakara asti. I'll show you here. Drashtum shaknoti va? Aniya prapane iti dhatu. Bhvadi ganasya dhatu asti. Prathamam maya kim karaniyam vadatu. न दृष्ट्वा वदतु। मया अत्र दर्शितमस्ति, परन्तु किमपि नास्ति स्क्रीन् इति मत्वा वदतु। नीय इति प्रापणे इति। भवानी भगिनी मा अन्येभ्यः अवसरं ददातु। इदानीं अन्ये कोऽपि वक्तुम् इच्छन्ति चेत् वदतु। प्रथमं धातुः कृपया वीडियो दर्शयतु भगिनी। I am unable to connect. Right. अद्य अहं बहिः अस्मि महोदय, अतः एव वीडियो न उद्घाटितवती। अस्तु। प्रथमं धातोः इत्संज्ञा कर्तव्यम्। वदतु कथं भवति? तत्र णि
अस्ति खलु ण्यकारः हलन्त्यम् इति सूत्रेण इत्संज्ञा भवति णी एव अवशिष्यते तदनन्तरं इदानीं धातोः वदतु आदौ वदतु। धातोः आदौ नकारः अस्ति तत्र नत्वं इति नोनः इति सूत्रेण नकारः आगच्छति नी इति भवति। इदानीम् एतत् कार्यं कृत्वा कीदृशः धातुः भवति अयम्? We have done the itsanya, we have done the satvadi karyani. Now we have to divide the dhatu, we have to identify the dhatu. Which type of dhatu it is? उभयपदी अस्ति किमर्थम् इत्युक्ते ण्यकारः अस्ति ण्यकारः इत्युक्ते स्वरितः स्वरितः इत्युक्ते यकारः अस्ति इति स्वरितः न ण्यकारः अस्ति एतेन कारणेन उभयपदी प्रत्ययः भवन्ति पुनश्च यदा धातुः यदा कोऽपि स्वरित स्वरः आसीत् अनुनासिक स्वरित स्वरः आसीत् तस्य इत् संज्ञा यदा भवति चेत् स्वरितः इत इति भवेत्। पर अत्र तु केवलं ण्यकारः अस्ति चेत् एव तस्य उभयपदी प्रत्ययः भवेत्। अस्तु सो नी इति अवशिष्यते। So when we have a ni, and as Bhagini has told, it will have both ubhay parasmepadi as well as atmanepadi pratyaya. So then we have get the rupa of nayati and nayate. Okay. So now what we have done is dhatu become in नो को नो भवति महोदय कारणात् नी भवति नी धातु कुत्र नी धातु भवति नी णोनः अनेन सो यदा वदि इति धातु अस्ति वदि वकार अकार दकार ह्रस्व इकार अनुनासिक वदि इति धातु अस्ति लिखित्वा प्रेषयतु एकवारम्। वदीं धातवः वद् अवशिष्यते। ईकारक हलन्त्यं संज्ञा वदि इति आगमः भवति महोदय। इदानीं वदि इति धातु अस्ति अस्मिन् किं भवति वदतु। नुमागमः भवति। वदामि वा महोदय? न अन्येभ्यः अवसरं ददातु। उषा भगिनी बहुकालात् तिष्ठति किमपि न वदति। उषा शर्मा भगिनी कृपया वदतु अस्मिन् किं भवेत्? बहुत इजी धातु है। हम लोग ने आत्मनेपदी धातु का सबसे पहला धातु यही है, हम लोग ने पढ़ा था। वदि धातु है। हाँ जी, उसमें नुमागम होता है तो वो वंद बन जाता है। तो क्यों नुमागम होता है? क्यों होता है? कैसी धातु को नुमागम होता है? भी भवानी जी ने सूत्र बोला था ना। जी जी, हम लोग ने आगम पढ़ा था, तभी भी हम लोग ने मित आगम कैसे होता है वो पढ़ा था। नुमागम होता है तो मित धातु है। कौन सा सूत्र से पढ़ा? मित है ना, जो वो लास्ट स्वर के बाद आएगा। हाँ, तो लेकिन कौन सी धातु में नुमागम होता है? वो तो कहाँ बैठेगा, वो नुम का बैठा दिया, नकार को कहाँ बैठा विदचोन्त्यात् परः, ये तो समझ में आया। अब नुमागम लेके आए वो कौन से सूत्र से, कैसे, किसको, सबको तो नहीं लगा सकते। नहीं, वो सूत्र याद नहीं आ रहा है सर। सूत्र की जरूरत नहीं। देखिए हम लोग आप धातु को देख के आप पहचानिए, सूत्र भूल जाइए। अभी
ये यहाँ पर ह्रस्व अनुनासिक इकार की संज्ञा है, जी, तो इकार। इसको बोलते हैं हम लोग इदित धातु। इदित धातु, जी, इदित, जो धातु इदित होती है उसमें नुमागम होगा। नुमागम होता है, इदितो नुम धातु हो। जी, सो यहाँ पर इद की धातु हो गई, तो पहले क्या हुआ, व व द, और द था, ठीक है। द, जी, उसके बाद में हुआ नुमागम होकर के व व न द, और न, सॉरी, न और द, द, तो यहाँ पर बैठ गया, क्योंकि वकार के बाद में एक ही स्वर है अकार जी, अकार, धातु में, तो एक ही अकार के पीछे आकर के बैठ गया, जी, ठीक है। जी, धातु हो गया वंद। वंद, समझ में आ रहा है सबको? जी, आम महोदय। तो नुमागम एंड उपधा दीर्घ। उपधायांच जो सूत्र है, कूर्द कूर्दते जिसमें है, उसमें कुर्द मूर्छ ऐसा जो धातु है उसके उपधा दीर्घ करना है। नाउ लकारस्य चयनम यदा भवतां विवक्षा लट लकारे वक्तुमिच्छति वा लोट लकारे इति भवतां विवक्षा। लकारस्य स्थाने तिंग प्रत्ययानां विधानम। So when we say lat lakara से प्रयोगम कर्तुम् इच्छामि, गच्छति इति रूपम हम निर्मातुम् इच्छामि। So गच्छति, इसमें मुझे क्या करना है, तो लकार के स्थान में पहले हुआ लट लकार हो गया, अब लट लकार के स्थान में मुझे लट लकार के तिंग प्रत्यय को उसको यूज करना है। यदि प्रथम पुरुष एक वचन में है गच्छति, तो प्रथम पुरुष एक वचन का ति जो है अथवा तिप प्रत्यय है वो मुझे लगाना पड़ेगा। ये लडादेश हुआ। लट लकार के स्थान में जो तिंग प्रत्यय आते हैं उसको लडादेश कहते हैं। समझ में आ रहा है ना सबको? नेक्स्ट टाइम सबको पूछूंगा मैं। सो नाउ कर्तरी कर्मणि भावे भवतां विवक्षा अस्ति। यदा कर्तरी अस्ति चेत किं भवेत्? यदि कर्तरी वाच्य हम लोग ने डिसाइड किया, हम लोग कर्तरी वाच्य में करना है, तो उसमें हमको क्या देखना है? कौन बताएगा? हाँ, भवानी वगैरह ना, अन्य को भी। आई वांट पार्टिसिपेशन फ्रॉम ऑल। कर्ता के ऊपर हाँ, जोर है, वो कर्तरी है। सबसे पहले हमको क्या करना है वो आप सोचिए। सार्वधातु, सार्व धातु धातोभ्यः। मैं हिंदी में बोलता हूँ, आपको समझ में आ रहा है ना? समझ में आ रहा है। सार्वधातु अधिकम विकर्ण प्रत्यय अधिकम तिंग प्रत्यय। तो मुझे सार्वधातु कैसे मालूम पड़ेगा? विकर्ण प्रत्यय मुझे कैसे मालूम पड़ेगा? लट लोट विधिलिंग लो। सबसे पहले आपने लट लकार लिया, ठीक है? लट लकार लिया, तो कौन सा गण का विकर्ण लगाना पड़ेगा मुझे? विकर्ण गोस बाय द गण। व्हाट विकर्ण? तो कौन सा गण का लगाना पड़ेगा? अविकर्ण प्रत्यय। किसका? पट, पट धातु। नहीं, फॉर धातु, फॉर द धातु विकर्ण प्रत्यय। तदनंतरम चलो ठीक है, जो धातु जो गण में है उस गण का विकर्ण लगाना पड़ेगा। अस्तु अस्तु, प्लीज कीप दिस इन माइंड। तो जब पठती करते हैं तो उसमें शायद तुदादि गण में है श प्रत्यय होगा, तो उसके जगह स्ना नहीं लगा सकते आप, ठीक है ना? तो उसमें नीच नहीं लगा सकते। तो आपको देखना पड़ेगा, जब आपको कर्तरी करना है तो सबसे पहले वो धातु कौन से गण में है, उस गण का विकर्ण क्या है, वो पहले बैठाना पड़ेगा। ठीक है? समझ में आ रहा है अभी तक सबको? महोदय। We'll do the अंग संज्ञा।
समय अस्ति। अच्छा, अङ्गसंज्ञाविषये किञ्चित् अनन्तरम् अग्रे वक्ष्यामि। तस्मात् पूर्वम् एका सूचना यथा मया उक्तमासीत्, मया दीयमाना अस्ति। अस्माकं वर्गे किञ्चित् अभ्यासवर्ग भवेत् इति मम चिन्ता अस्ति, चिन्तनम् अस्ति। मम भगिनी ज्योत्स्ना भगिनी सः अभ्यासवर्गं स्वीकर्तुं सा she has become ready, agreed to take the Abhyas Varga, and I am thankful to her for taking the Abhyas Varga. So I will be forming an Abhyas Varga Gana separately, or I will request her, those who can join, we have to be very diligent. She is a very strict teacher. So you better be learning and come. So she will, or I will make a new Gana or new group for the learning purpose Swadhyaya only, and timings of it will be discussed as per her convenience. That is only I wanted to say, and I had requested her to come and visit. Bhagini kimapi vaktum ichchati chet vadatu. No, sir, I think Mahodaya said it the other way around. I'm a novice, I'm a rookie in Vyakarana. You guys have finished almost 18 to